श्री गुरुभ्यो नमः हरिः ओम। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वतो वृत्वात्यतिष्ठद्दशाङ्गुलम्। पुरुष एवेदं सर्वं यद्भूतं यच्च भव्यम्। उतामृतत्वस्येषा आनो यदन्ने एनातिरोहति। एतावा आनस्य महिमातो ज्यायांश्च पूरुषः। पादोऽस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि। त्रिपादोर्ध्व उदैः पुरुषः पादोऽस्येह भवत्पुनः। ततो विश्वं व्यक्रामत्साशनानशने अभि। तस्माद् विराळ जायत विराजो अधिपुरुषः। स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः। यत्पुरुषेण हविषा देवा यज्ञमतं वत। वसन्तो अस्यासीदाज्यं ग्रीष्म इद्भः शरद्धभिः। तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः। तेन देवा अयजन्त साध्या ऋषजश्च ये। तस्माद्यज्ञात्सर्वहुतः संभृतं पृषदाज्यम्। पशून्तांश्चक्रे वाजव्या आनारण्यान् ग्राम्याश्च ये। तस्माद्यज्ञात्सर्वहुतरचः सामानि जज्ञिरे। छन्दांसि जज्ञिरे तस्माद्यजुस्तस्मादजायत। तस्मादश्वा अजायन्त ये केचो भजादतः। गावो ओह जज्ञिरे तस्मात्तस्माज्जाता अजावयाः। यत्पुरुषं व्यदधुःकतिधाव्यकल्पयन् मुखं किमस्य कौ बाहूका ऊरूपादा उच्येते। ब्राह्मणोऽस्य मुखमासीद् बाहूरा जन्यः कृतः। ऊरू तदस्य जद्वैश्यः पद्भ्यां शूद्रो अजायत। चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत। मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत। नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौः समवर्तत। पद्भ्यां भूमिर्दिश श्रोत्रात्तथा आलोकाम् अकल्पयन्। सप्तास्या आसन् परिधजस्त्रिः सप्त सविधः कृताः। देवायद्यज्ञन्तन् वाना अबध्नन् पुरुषं पशुम्। यज्ञेन यज्ञमजजन्त देवास्तानि धर्माणि प्रथमान्या आसन्। ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ शान्तिः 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 हरिः ॐ।